अथ श्री नवग्रह पीडाहर स्तोत्रम श्री गणेशाय नमः। ग्रहाणामादिरादित्यो लोकलक्ष्मीधारकः विषमस्थान संबुधन पीडामहृतमेरविः रोहिणीश सुधामूर्ति सुधागात सुदासनः विषमस्थान संबुधन पीडामहृतमे विदुः भूमिपुत्रो महातेजां जगतां वैकृसः वृष्टिकृदृष्टिहरदाज पीडामहृतमे कुजः उत्पातरूपजगतां चंद्रपुत्रो महारथिः सूर्यप्रियकरो विद्वान् पीडामहृतमे बुधः देवमंत्री विशालाक्ष सदा लोकहिते रतः अनेक शिष्य संपूर्णः पीडामहृतमे गुरुः दैत्यमंत्री गुरुस्तेषां प्राणदर्श महामतिः प्रभुस्ताराग्रहणञ्च पीडामहृतमे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः मंदचारप्रसन्नात्मा पीडामहृतमे शनिः महाशिरा महाभक्तो दीर्घदंशो महाबलः अतनुश्चोदोकेशस्य पीडामहृतमे शिखी अनेकरूपवर्णस्य शतशोतसहस्रशः उत्पातरूपजगतां पीडामहृतमे तमः इति श्री ब्रह्मांडपुराणे पुराणोक्त नवग्रह पीडाहर स्तोत्रं संपूर्णं श्री आदित्यादि नवग्रहदेवता प्रियतां नमः।